नमस्ते। यदा अहम् आरम्भे किरातार्जुनीयस्य पठनम् आरब्धवान् तदा अन्तर्जाले अस्मिन् महाकाव्यस्य विषये किमपि न आसीत्। दुःखितः अहमेकं निश्चयं कृतवान्। यदा अहं किरातार्जुनीयस्य विषये किञ्चित् ज्ञानं सम्पादयामि तदा अहम् अधीताः विषयाः अन्तर्जाले स्थापयामि इति निश्चयः। अतः इतः परं प्रतिसप्ताहं नो चेत् प्रतिसप्ताहद्वयम् अहम् एकस्य किरातार्जुनीयस्य पद्यस्य विग्रहं कृत्वा अन्तर्जाले स्थापयामि। भवताम् उपयोगाय भवतु इत्येव मम प्रार्थना। इदानीम् अहं किरातार्जुनीयस्य किञ्चित् सारं वदामि। मध्ये मध्ये चित्राणि चलचित्राणां कश्चन अंशाः च योजयामि दर्शनार्थम्। अस्तु, महाकविश्रीभारवीप्रणीतं किरातार्जुनीयम् इति काव्यं महाभारते एका विज्ञाता कथा। एषा प्रसिद्धा कथा शिवार्जुनयोः युद्धं विवृणोति। कथा एवं गच्छति। युधिष्ठिरः दुर्योधनस्य शासनावस्थाम् अवगन्तुम् एकं गुप्तचारं किरातं हस्तिनापुरं प्रति प्रेषयति। सः ब्रह्मचारिवेषधारी किरातः हस्तिनापुरात् आगत्य युधिष्ठिरं प्रति वदति, हे युधिष्ठिर, दुर्योधनः धार्मिकं राज्यशासनं करोति। तस्य राज्ये लक्ष्म्याः अनुग्रहः सर्वत्र प्रवर्तते। नदीषु जलस्य सम्प्लवनं, तेन कृषिवलानां क्षेत्रेषु सस्यानां वर्धनमस्ति। जनाः सुखिनः सन्ति। तं बलवन्तं दुर्योधनं जेतुं सरलं कार्यं न। एतां सूचनाम् उक्त्वा वनेचरः अगच्छत्। द्रौपदी किरातस्य वचनं श्रुत्वा उक्तवती, हे युधिष्ठिर, अस्माकं दुरवस्थां कष्टानि च न अवगच्छति वा? अस्मान् प्रति कृतापराधस्य दुर्योधनस्य विनाशं करोतु, युद्धाय सिद्धतां करोतु इति उत्साहेन उक्तवती। अन्यपाण्डवाः भीमार्जुननकुलसहादेवाः द्रौपद्याः वचनानि अङ्गीकृतवन्तः। तथापि युधिष्ठिरस्य स्थिरनिश्चयः, शान्तिः एव अस्माकं स्वभावः, दुष्टानाम् अन्ते विनाशं भवत्येव, त्वरा मा भवतु। तदा महाभारतलेखकः व्यासमुनिः पाण्डवानाम् आश्रमं प्रविष्टवान्। युधिष्ठिरः व्यासस्य पूजासत्कारं कृत्वा ऋषेः आगमनहेतुं पृष्टवान्। व्यासः उक्तवान्, इदानीं धार्तराष्ट्राः शास्त्रसङ्ग्रहणं कुर्वन्तः सन्ति। तव सहोदरः अर्जुनः अपि शस्त्रसङ्ग्रहणं कुर्यात्। शिवम् आराधयित्वा तस्मात् पाशुपतास्त्रं स्वीकर्तव्यम्। दुर्योधनस्य पराजयं कारयितुम् एतत् अस्त्रम् आवश्यकम्। एतानि निर्देशवचनानि उक्त्वा व्यासः अगच्छत्। सद्यः अर्जुनः सशरचापहस्तः इन्द्रकीलपर्वतं, तस्य तपस्थलं प्रति प्रस्थितः। किञ्चित् कालानन्तरं पर्वतः प्राप्तः तेन। तत्र अर्जुनस्य घोरं तपः आरब्धम्। तपसा तं परितः विद्यमानाः क्रूरमृगाः निरुपद्रवाः जाताः। वातावरणं शान्तियुक्तम्। किन्तु अर्जुनस्य तपसा तत्रत्यानां किरातानाम् आहारसङ्ग्रहणे क्लेशोऽभूत्। अतः ते इन्द्रस्य समीपं गत्वा तेषां कष्टानि च उक्तवन्तः। इन्द्रः अर्जुनस्य उग्रतपसा हृष्टः, किन्तु कौन्तेयस्य अर्जुनस्य ऐकाग्र्यं परीक्षितुम् इष्टवान्। अतः सः सुन्दरीः अप्सरसः अर्जुनस्य आकर्षणं कर्तुं प्रेषितवान्। किन्तु तस्य पाण्डवस्य मनः न चञ्चलम्। सः जितेन्द्रियः, दृढनिश्चयः अपि। सन्तुष्टः इन्द्रः अर्जुनस्य समीपं गत्वा तस्य आशीर्वादं दत्तवान्। एकस्मिन् दिने मूक इति वराहरूपः राक्षसः अर्जुनस्य तपोभङ्गं कृतवान्। अर्जुनः क्रुद्धः। सः दानवस्य हननं कर्तुं सिद्धः। किन्तु तस्मिन्नेव समये
किरातवेषधारी महेश्वरः प्रविष्टवान्। तौ उभौ शिवार्जुनौ समकालं भानौ क्षिप्तवन्तौ। यदा तौ बाणौ स्वीकर्तुं गतवन्तौ तदा अर्जुनः उक्तवान्, हे किरात, गच्छ, एषः मम वराहः बाणश्च। किन्तु शिवः तस्मिन्नेव स्थाने स्थितवान्। अर्जुनः अतीव कुपितः। शिवार्जुनयोः महायुद्धः जातः। बहवः अस्त्रशस्त्राणि विमुक्तानि। परन्तु किञ्चित् कालानन्तरम् अर्जुनः एषः किरातः सामान्यः न इति चिन्तयित्वा शिवस्य पादं गृहीतवान्। सन्तुष्टः शिवः स्वस्वरूपं स्वीकृत्य अर्जुनस्य आशीर्वादं कृतवान्। तदा अर्जुनः अवदत्, शत्रुनाशार्थं मह्यं पाशुपतास्त्रं यच्छतु कृपया। अस्तु इति उक्त्वा शिवः अदृश्यः जातः। तदा सिद्धार्थः अर्जुनः आश्रमं प्रति प्रस्थितः। इत्येव किरातार्जुनीयस्य सारः। अग्रिमसप्ताहे अहं किरातार्जुनीयस्य प्रथमपद्यस्य विग्रहं करोमि। तद्द्रष्टुं कृपया सब्स्क्रैब् कुर्वन्तु। धन्यवादः।